ततो युद्धपरश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुमप्यागतो रणम् उपगम्य ब्रब्रामम् अगस्त्यो भगवान् सदा राम राम महाबाहो शुभुयं सनातनं येन सर्वानयं वत्सा समरे विजयिष्यसे आदित्याहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपं नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यम् सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्वविवस्वन्तं भास्करम्बुवरेश्वरं सर्वदैवात्मकौलेश तेरस्विरश्मि पावनः एष देवासुगणान् लोकान् पातिलमस्ति एष ब्रह्मा च विष्णुश्च यमसोमो यमां पति पितरो वसमसाध्या अश्विनो मरुतो मनुः वायुर्वनि वाय। प्रजाप्राणा ऋतुकर्ता प्रभाकरः आदित्य सविता सूर्य खगपुषा गभस्ति मान् सुवर्णसदृशो बाण्यरेता दिवाकरः हरिदश्वासहस्राचि सप्तसप्तिर्मरीचि मा त्रिमिरोन्मथनासम् स्वस्ता मार्तण्डकोऽसुमान् हिरण्यगर्वाशिशिरस्तपनो हस्करो रमिः अग्निर्गर्वोदिते पुत्रशङ्खशिशिरनाशनः व्योमनाथस्तमो वेदी विव्यजिसामपायदर्विष्ठिरपां मित्रो व्यन्द्यवीतिप्लवं नमः आतपि मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वमहातेजाः रक्तः सर्वोभवोद्भवः नक्षत्रग्रताराणा अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु नमः पूर्वाय गिरये पश्चिमाय नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जय भद्राय हर्यश्वाय नमो नमः नमो नमः आदित्याय नमो नमः नमः पुग्राय वीराय सारङ्गाय नमो नमः नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तुते ब्रह्मेश्वनाच्युतेशाय सूर्यायादित्यवर्जसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमुग्नाय हिमग्नाय शत्रुघ्नाय मृतात्मने कृतघ्नग्नाय देवाय ज्योतिषाम्बतये नमः तप्तचामिकराभाय हरये विश्वकर्मणे नमस्तमोमविनिघ्नाय रुचये लोकसाक्षिणै नाशत्यैष वैभूतं तमेष श्रुतिप्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिः एषु सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एषु च वाग्निोत्रं च फलं च देवाश्चक्रतवश्चैव क्रतूनां फलमेव च यानि कृत्याभिलोकेषु सर्वेषु परमं प्रभु एरमापत्सु वृच्छेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चि नावसीदतिराघव पूजयस्वेदमेकाग्रो देवदेवं जगद्पतिम् एतत् जत्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं तं जयिष्यसि एवमुक्त्वा ततोऽगस्त्यो जगां स यथागतम् महातेजा नष्टशोभो भवत्तदा दारयामात् प्रीतो राघव प्रयतात्मवान् आदित्यं प्रेक्षज स्वेदं परमं हर्षं वाप्तवान् त्रिराचम्या शुचि भूत्वा धनुराधाय वीर्यवान् रावणं प्रेक्ष्य दृष्टात्मा जयार्थं समुपागतम् सर्वयज्ञता वृतस्तस्य वदेभव अतुरविरवन्निरीक्ष रामं मुदिता मना परमं गहिष्यमाण निश्चरपति संशयं मृदित्वा सुरगणं मध्यगतो इति आदित्यस्तोतम्